महाविद्यायै नमः, श्रीविद्यायै नमः, कामदेविदायै नमः, श्रीहोणहासनी विद्यायै नमः, त्रिकूटायै नमः, कामकोटिकायै नमः, कटाक्षकिङ्करीभूतकमलाकोटिहेमिकायै नमः, शिरस्थितायै नमः, चन्द्रनिभायै नमः, बालस्थायै नमः, हृदयस्थायै नमः, कविप्रख्यायै नमः, इन्द्रधनुप्रभायै नमः, हृदयस्थायै नमः, कविप्रख्यायै नमः, त्रिकोणान्तरदीपिकायै नमः, दाक्षायिन्यै नमः, दैत्यहन्त्यै नमः, दक्षयज्ञविनाशिन्यै नमः, धरान्दोलितदीर्घात्यै नमः, धरहासदुरन्मुख्यै नमः, गुरुमूर्त्यै नमः, गुरुणवे नमः, गोमात्रे नमः, गुहजन्मभुवे नमः, देवेशी नमः, दण्डनीकृष्णायै नमः, सहरागाशरोहिण्यै नमः, प्रतिबन्मुख्यरागानन्दनिधिमण्डलभूषितायै नमः, कलात्मिकायै नमः, कलानादायै नमः, काव्यालापविनोदिन्यै नमः, सदामृतरमावाणी रत्नलक्ष्मीहेमिकायै नमः, आदिशक्त्यै नमः, अमेयायै नमः, आत्मने नमः, परमायै नमः, पावनाकृतये नमः, अनेककोटिब्रह्माण्डजनन्यै नमः, नित्यविग्रहायै नमः, क्लीङ्कारिण्यै नमः, केवलायै नमः, मुख्यायै नमः, कैवल्यपदायै नमः, त्रिपुरायै नमः, त्रिजगत्संज्ञायै नमः, त्रिमूर्त्यै नमः, त्रिहृदयश्री नमः, त्रिक्षर्यै नमः, यज्ञगन्धाख्यायै नमः, सिन्दूरजगानिदायै नमः, मायै नमः, शैलेन्द्रहृदयायै नमः, गौरी नमः, गन्धर्वदेव्यायै नमः, विश्वगर्भायै नमः, कर्णगर्भायै नमः, अमरदायै नमः, वागवीसत्यै नमः, ज्ञानकन्यायै नमः, अपरिच्छेद्यायै नमः, ज्ञानदायै नमः, ज्ञानविग्रहायै नमः, सर्ववेदान्तसन्देश्यायै नमः, सत्यानन्दस्वरूपिणे नमः, लोपामुद्रार्चितायै नमः, लीलाकृतब्रह्माण्डमण्डलायै नमः, अदृश्यायै नमः, दृश्यरहितायै नमः, विज्ञात्रै नमः, वेद्यभजितायै नमः, रोगिण्यै नमः, रोगदायै नमः, रोग्यायै नमः, योगानन्दायै नमः, युगन्धरायै नमः, इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणे नमः, सर्वाधारायै नमः, सुप्रतिष्ठायै नमः, सतसस्रूपधारिण्यै नमः, अष्टमूर्त्यै नमः, राजेन्द्रै नमः, लोकयात्रा विराजिन्यै नमः, एकाकिन्यै नमः, भूमरूपायै नमः, निर्वीरायै नमः, द्वैतवर्जितायै नमः, अन्नदायै नमः, वसुधायै नमः, वृद्धायै नमः, ब्रह्मात्मैकस्वरूपिण्यै नमः, बृहत्यै नमः, ब्राह्मण्यै नमः, ब्राह्मी नमः, ब्रह्माण्डायै नमः, परिप्रियायै नमः, बाधारूपायै नमः, बृहत्सेनायै नमः, भावाभाववरदायै नमः, सुखाराध्यायै नमः, सुभगवती नमः, शोभनायै नमः, सुलभायै नमः, गत्यै नमः, राजराजेन्द्रै नमः, राज्यराजन्यै नमः, राज्यवल्लभायै नमः, राजत्रिपायै नमः, राजपीठनिवेशितविलासितायै नमः, राज्यलक्ष्मी नमः, कोशनाथायै नमः, चतुरङ्गबलेशन्यै नमः, साम्राज्यराजन्यै नमः, सत्यसन्तायै नमः, सागरमेखलायै नमः, दीक्षितायै नमः, दैत्यशमन्यै नमः, सर्वलोकवशङ्कर्यै नमः, सर्वात्रदात्रै नमः, सावित्रै नमः, सच्चिदानन्दरोहिण्यै नमः, देशकालावरिच्छिन्नायै नमः, सर्वगायै नमः, सर्वमोहिन्यै नमः, सरस्वत्यै नमः, शास्त्रमय्यै नमः, उगाम्बायै नमः, मुख्यरूपिण्यै नमः, सर्वोपाधिनिर्मुक्तायै नमः, सदाशिवपतिवरदायै नमः, सम्प्रदायशक्त्यै नमः, साधुवे नमः, जै नमः, गुरुमण्डलरूपिण्यै नमः, कुलोत्तीर्णायै नमः, भगाराध्यायै नमः, मायायै नमः, मधुमत्यै नमः, मत्यै नमः, गणाम्बायै नमः, मुख्यकाराध्यायै नमः, कोमलाङ्गी नमः, गुरुप्रियायै नमः, सुगन्धायै नमः, सर्वतन्त्रये नमः, दक्षिणामूर्तिरूपिण्यै नमः, सनकादि समाराध्यायै नमः, शिवज्ञानप्रदायिन्यै नमः, विश्वनायै नमः, आनन्दगणिकायै नमः, प्रेमरूपायै नमः, प्रियङ्कर्यै नमः, नामपारायणप्रियायै नमः, नन्दिविद्यायै नमः, कटेश्वरी नमः, मिथ्याजगदस्थानायै नमः, मुक्तिदायै नमः, मुक्तिरोगिण्यै नमः, काव्यप्रियायै नमः, सजगन्यै नमः, लज्जायै नमः, लम्बानि नमः, भवदावसुधाकर्यै नमः, पापारण्यदमाननायै नमः, सौभाग्यदूरवादूरायै नमः, जरास्वान्तरविप्रभायै नमः, भाग्यादिदर्शिकायै नमः, भक्तचिन्तनेयै घनाघनायै नमः, रोगप्रबलतपोण्यै नमः, मृत्युदारुकुटारिकायै नमः, महेशन्यै नमः, महारायै नमः, महाकाशायै नमः, महाजनायै नमः, अपर्णायै नमः, चण्डिकायै नमः, चण्डमुण्डासुरविभूषिण्यै नमः, क्षराक्षरात्मिकायै नमः, सर्वलोकेश्यै नमः, विश्वधारिण्यै नमः, त्रिवर्गदात्रै नमः, शुभकायै नमः, त्र्यम्बकायै नमः, त्रिगुणात्मिकायै नमः, स्वर्गामवर्गदायै नमः, शुद्धायै नमः, जपापुष्पविभागन्यै नमः, ओजोगन्यै नमः, युधिधरायै नमः, यज्ञरूपायै नमः, प्रियवरायै नमः, दुराराध्यायै नमः, दुरागृहायै नमः, पादनीकुसुमप्रियायै नमः, महत्यै नमः, मेरुहृदयायै नमः, मन्दारकुसुमप्रियायै नमः, विराराध्यायै नमः, विराड्रूपायै नमः, विरजसे नमः, विश्वरोमुक्त्यै नमः, प्रत्यग्रूपायै नमः, प्रणवकाशायै नमः, मार्ताण्डभैरवाध्यायै नमः, मन्त्रिणे चक्राधिपये नमः, त्रिपुरेश्यै नमः, जयश्रियायै नमः, स्त्रीविद्यायै नमः, पराबलायै नमः, सत्यज्ञानानन्दरूपायै नमः, कामलस्य परायणायै नमः, समर्पिते नमः, कलामालायै नमः, काममुखे नमः, कामलोभिन्यै नमः, कलाङ्गरे नमः, काव्यकलाय नमः, रसज्ञाय नमः, रसदेवतरे नमः, मुक्ताय नमः, पुरातनाय नमः, पूज्याय नमः, पुष्कराय नमः, पुष्करेक्षणाय नमः, परस्मै ज्योतिषे नमः, परस्मै धाम्ने नमः, परमानवे नमः, परात्मनाय नमः, पादहस्ताय नमः, पादहस्ते नमः, परमन्त्रविभेदिने नमः, मूर्ताय नमः, मूर्ताय नमः, अनित्यदृष्टाय नमः, मुनिमानहंसिकाय नमः, सत्यव्रताय नमः, सत्यरूपाय नमः, सर्वान्तर्यामिणे नमः, सत्ये नमः, ब्रह्माण्ये नमः, ब्रह्मणे नमः, हिरण्ये नमः, बहुरूपाय नमः, गुणातीताय नमः, प्रचवत्रे नमः, प्रचण्डाय नमः, आज्ञाय नमः, प्रतिष्ठाय नमः, प्रकटागतये नमः, प्राणेशन्यै नमः, प्राणदात्रे नमः, पञ्चाहस्तीररोगिण्यै नमः, शृङ्गलाय नमः, विविधस्थाय नमः, प्रियपात्रे नमः, प्रियप्रसवे नमः, मुकुन्दाय नमः, मुक्तिनिलयाय नमः, मूलविग्रहरोगिण्यै नमः, भावज्ञाय नमः, भवनप्रज्ञै नमः, भवचक्रप्रवर्तिन्यै नमः, छन्दसाराय नमः, शास्त्रधाराय नमः, मन्त्रधाराय नमः, फलोवरिण्यै नमः, उदानकीर्त्यै नमः, उत्तमवैभवाय नमः, मरणरोगिण्यै नमः, जन्ममृत्युजरादत्तजलविश्रान्तिदायिन्यै नमः, सर्वोपनिषद्दुःखाय नमः, काञ्चनीलकलात्मिकाय नमः, गम्भीराय नमः, गणादत्ताय नमः, गर्विताय नमः, दानवरूपाय नमः, कल्पनारहिताय नमः, काष्ठाय नमः, प्रकाशाय नमः, कान्तान्तविग्रहाय नमः, कार्यकारणविमुक्ताय नमः, कामकेलीतरङ्गिताय नमः, कनकनकनारङ्गाय नमः, लीलाविग्रहधारिणे नमः, अजाय नमः, षड्विघ्नमुक्ताय नमः, मोक्षाय नमः, क्षिप्रप्रदायिने नमः, अन्तर्मुखसमाराध्याय नमः, बहिर्मुखदुर्लभाय नमः, त्रयी नमः, त्रिवर्गनयाय नमः, त्रस्थाय नमः, त्रिपुरमालिन्यै नमः, निरामाजाय नमः, निरालम्बाय नमः, स्वात्मारामाय नमः, सुधास्वती नमः, संसारवल्यन्यसमुद्धरणमन्दिराय नमः, यज्ञप्रियाय नमः, यज्ञकर्त्रे नमः, यजमानस्वरूपिणे नमः, धर्माधाराय नमः, धनापेक्षाय नमः, धनधान्यविवर्धिने नमः, विप्रप्रियाय नमः, विप्ररूपाय नमः, विश्वभ्रमणकारिणे नमः, विश्वभ्राताय नमः, विष्णुमावाय नमः, वैष्णव्यै नमः,